ब्राह्मणो अकारिषमकारिषन्दधिक्राह्मणो दधिक्राह्मणो अकारिषञ्जिष्णोर्जिष्णोरकारिषन्दधिक्राह्मणो दधिक्राह्मणो अकारिषञ्जिष्णोः ्रावण्णोदधिक्रावण्णो अकारिषञ्जिष्णोर्जिष्णोरकारिषन्दधिक्रावण्णोदधिक्रावण्णो अकारिषञ्जिष्णो धिक्रावण्ण इति दधि रावण्णः कारिषञ्जिष्णोर्जिष्णोरकारिषमकारिषञ्जिष्णोरश्वस्यास्वस्य जिष्णोरकारिषमकारिषञ्जिष्णोरश्वस्य कारिषञ्जिष्णोर्जिष्णोरकारिषमकारिषञ्जिष्णोरश्वस्याश्वस्य जिष्णोरकारिषमकारिषञ्जिष्णोरश्वस्य जिष्णोरश्वस्याश्वस्य जिष्णोर्जिष्णोरश्वस्य वाजिनो वाजिनोश्वस्य जिष्णोर्जिष्णोरश्वस्य वाजिना जिष्णोरश्वस्याश्वस्य जिष्णोर्जिष्णोरश्वस्य वाजिनो वाजिनो अश्वस्य जिष्णोर्जिष्णोरश्वस्य वाजिनः अश्वस्य वाजिनो वाजिनोऽश्वस्याश्वस्य वाजिनः अश्वस्य वाजिनो वाजिनो अश्वस्याश्वस्य वाजिनः वाजिन इति वाजिनः वाजिन इति वाजिनः सुरभिसुरभिनो मुखा मुखा न सुरभिसुरभिनो मुखा सुरभिसुरभिनो मुखा मुखा न सुरभिसुरभिनो मुखा मुखा नो नो मुखा करत् करन्मुखा नो नो मुखा करत् मुखा करत् करन्मुखा मुखा करत् प्रकरन्मुखा मुखा करत् प्र प्रकरत्करत्प्रणो नः प्रकरत्करत्प्रणः प्रकरत्करत्प्रणो नः प्रकरत्करत्प्रणः प्रणायोष्यायोषि प्रणायोगश्यायोगुंषि नः प्रणायोगुंषि आयोष्यायोंषि नो न आयोंषि कारिषत् कारिषदायोंषि नो न आयोंषि कारिषत् आयोगश्यायोगुंषि नो न आयोगुंषि तारिषत् कारिषदायोगुंषि नो न आयोगुंषि तारिषत् आयोषितारिषत् आपोहिष्याप आपोहिष्ठस्तह्याप आपोहिष्ठ आपोहिष्याप आपोहिष्ठस्तह्याप आपोहिष्ठ हिष्ठस्तहिष्ठामयो भुवो मयो भुवस्थहिष्ठामयो भुवः हिष्ठस्थहिष्ठामयो भुवो मयो भुवस्थहिष्ठामयो भुवः सामयो भुवो
भूमयो भूमस्थस्थामयो भूमस्थास्थामयो भूमस्थस्थामयो भूमस्थामयो भूमयो भूमस्थस्थामयो भूमस्थास्थामयो भूमस्थस्थामयो भूमस्थाः स्तामयो भुगो ओमयो भुवस्तानो नस्तामयो भुगो ओमयो भुवस्तानाः भुवस्तास्तामयो भुवोमयो भुवस्तानो नस्तामयो भुवोमयो भुवस्तानः यो भुव इति मयः भुवः स्थान ऊर्जे स्थान ऊर्ज ऊर्जे नस्तास्थान ऊर्जे ऊर्ज ऊर्जे नो न ऊर्जे दधातन दधातनोर्जे नो न ऊर्जे दधातन ऊर्ज ऊर्जे नो न ऊर्जे दधातन दधातनोर्जे नो न ऊर्जे दधातन ऊर्जे दधातन दधातनोर्ज ऊर्जे दधातन ऊर्जे दधातन दधातनोर्ज ऊर्जे दधातन धातने की दधातन धातने की दधातन महेरणाय महे महेरणाय चक्षसे चक्षसेरणाय महे महेरणाय चक्षसे महेरणाय रणाय महे महेरणाय चक्षसे चक्षसेरणाय महे महेरणाय चक्षसे णाय चक्षसे चक्षसे रणाय रणाय चक्षसे रणाय चक्षसे चक्षसे रणाय रणाय चक्षसे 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 शिवतमः यो यो वश्यवतमः शिवतमो भो यो यो वश्यवतमः शिवतमः शिवतमो भो वश्यवतमो रसो रसः शिवतमो भो वश्यवतमो रसः शिवतमः शिवतमो भो वश्यवतमो रसो रसः शिवतमो भो वश्यवतमो रसः शिवतमो रसो रसः शिवतमः शिवतमो रसस्तस्य तस्य रसः शिवतमः शिवतमो रसस्तस्य शिवतमो रसो रसः शिवतमः शिवतमो रसस्तस्य तस्य रसः शिवतमः शिवतमो रसस्तस्य इति शिवतमः शिवतम इति शिवतमः रसस्तस्य तस्य रसो रसस्तस्य भाजयत भाजयत तस्य रसो रसस्तस्य भाजयत रसस्तस्य तस्य रसो रसस्तस्य भाजयत भाजयत तस्य रसो रसस्तस्य भाजयत तस्य भाजयत भाजयत तस्य तस्य भाजयते हेह भाजयत तस्य तस्य भाजयते तस्य भाजयत भाजयत तस्य तस्य भाजयते हेह भाजयत तस्य तस्य भाजयते भाजयते हेह भाजयत भाजयते हनो न इह भाजयत भाजयते हनाः भाजयत भाजयते हनो न इह भाजयत भाजयते हनः हनः हनो न इह
नमः शुकिरिव मातरो मातरा शुकिरिव शुकिरिव मातरा शुकिरिवेव शुकिरु शुकिरिव मातरो मातर इव शुकिरु शुकिरिव मातरः शुकिरिवेत्यो शुकिरिव मातरो मातर इवेव मातरः मातर इति मातरः मातर इति मातरः तस्मै तस्मा अरङ्गमामगमामारं तस्मै तस्मा अरङ्गमाम अरमरं तस्मै तस्मा अरङ्गमामगमामारं तस्मै तस्मा अरङ्गमाम अरङ्गमामगमामारमरं गमामवो वो गमामारमरं गमामवः यस्य जनयथा जनः इति नः